शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विशजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः जन्माद्यस्य यदोन्नयतिरदच्चार्तेषु विघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतां यदा विनिमयो यत्र सर्गो वृषा दाना स्वयं सदा निरस्तकोकं सत्यं वरं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यं हृद्यद्वरुध्यते कृतिभिः शुश्रूषभिः चक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखदातमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वतीं व्यासं ततो जयमुदीरयात् जं प्रपचन्दमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेति तन्मयतया तरवो विनेदूतं सर्वभूतहृदयं मणिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकमध्यात्मकं दिपितितीर्षितां तमोदं संसारिणां करुणयाक पुराणगोक्यं तं व्याससूनमुपयामि गुरुं मुनीनां मूगं करोति वाचालं पङ्गुं लक्ष्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदै साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यां विदुसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवद्गं तरं ब्रह्म भासदां पुरतो मम भूतेर्महद्भिर्य इमा पुरो विभु निर्माय शेदे यदमुषु भूरुषः भुङ्क्ते गुणान् षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि हे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः अथ चतुर्दशोऽध्यायः स होवाच य एष देहात्ममानिनां सत्त्वादिगुणविशेषविकल्पितकुलशा कुशलसमवराः निर्मित विदित देहा बलिभिर्वियोग संयोगनाद्यनादि संसारुणानुभवस्य द्वारभूतेन षडिन्द्रियवर्गेण तस्मिन् दुर्गाद्ववदसुमेघ अध्वन्यापदित ईश्वरस्य भागवतो विष्णोर्व शवर्तिन्यां मायया जीवलोकोऽयं यदा वणिस्सार्थोऽर्थपरः स्वदेह निष्पादित कर्मानुभवः श्मशानवद शिवतमायां संसाराडव्यां गदो नाद्याभि विफल बहु प्रतियोगस्ते तत्तापोपशमनीं हरिगुणचरणारविन्द मधुकरानुपदवीम् अवरुन्धे यस्यामु ह वा एते षडिन्द्रिययामानका कर्मणा दस्यव एव ते तद्यदा पुरुषस्य धनं यत्किञ्चिद्धर्मौपैकं बहुचक्रादिगतं साक्षात् परमपुरुषाराधनलक्षणो यो असौ धर्मस्थं तु सांबराय उदाहरन्ति तदर्म्यं धनं दर्शन स्पर्शन श्रवस्यास्वदन नाभघ्राण संकल्प व्यवसाय गृहग्रामोपभोगेन कुनादस्याजिदात्मनो यदा सार्थ्यस्य विलुम्बन्ति अदच्च यत्र कौडुम्बिका दारापत्यादयो नाम्ना कर्मणा मृग श्रीलागा एव निच्छदोभि कदर्यस्य कुडुम्बिन उदरण कवत् संरक्ष्यमाणं मिषदोभि हरन्ति यदा ह्यनुवत्सरं कृष्णुमाणम् अप्यदग्धबीजं क्षेत्रं पुनरेवावचन काले गुलमत्रिण विरुद्धि वहरमिव भवत्येवमेव गृहाश्रम कर्मक्षेत्रं यस्मिन् हि कर्माण्युत्सीदन्ति यदयं कामकरन्द एष आवस्तः तत्र गदो दंशमशगः समापस दैर्मनुज्जै शलभ शकुन्दत स्करं मूषकादिभिरुपर्युध्यामान बहिप्राण क्वचित् परिवर्तमानो अस्मिन् द्वन्द्व विद्याकामकर्मभिरुपरक्त मनस्सानुपपन्नार्थं नरलोकं गन्धर्वनगरमुपवन्नमिति मिथ्यादृष्टरनुपश्यति तत्र च क्वचिदादपोदकनिभान् विषयानुपदावति वनदोप नव्यवायादिव्यसनलोलुपः क्वचिचाशेषदोषनिषदनं पुरीश विशेषं त्वद्वगर्णगुणनिर्मिमामदि सुवर्णमुपादित्स्यत्यग्दिग्नकामकादर इवोमुकल्पिजाशम् अध कदाचिन्निवासपानीयद्रवणाद्यनेकात्मोपजीवनाभि निवेश एतस्यां संसाराडव्यामिदस्तद परिधावति क्वचिच्च भात्याप्यया प्रमोदयारोकमारोपितस्तत्कलालरजसा रजनीभूत इवा साधु मर्यादो रजलक्ष्वलक्षोऽपि दिग्देवता
सर्वदा अधिरजस्वलमधिर्न बिजानादि क्वचिद्रग्गदवगन्धविषयवैतत्यस्त्वयं परिभिद्यानेन बिभ्रंशिदुस्मृतिस्तय्यैव मरीचोपदि प्रायं स्थाने वाभिधावति क्वचिद्दुकूलचच्छिल्ली स्वन वदति पुरुषरभसाडोपं प्रत्यक्षं परोक्षं वा रिपुराजकुल निर्भत्सितेनादिव्यदितकर्ममूलहृदयः स यदा दुग्धपूर्वसुहृदस्तदा कारसक्करारा तुण्डाद्य पुण्यद्रुमलवा विशोदपानव उभय यदार्थ शून्य द्रविडान् जीवन्मृदान् स्वयं जीवन् म्रियमाण उपादावधि एकसादल प्रसंगा निकृत मदिर्व्युदित सरोद स्खलनवद् उभयदोऽपि दुःखदं पाण्डगमभियाति यदा तु परबाधयान्त आत्मने नोपनमदि तदा हि पितृपुत्र बहिष्मद पितृपुत्रान् वास खलु भक्षयति क्वचिदासाद्य गृहं भाववत् प्रियार्थविदुरमसुखोर्दर्कं शोकाग्निना दह्यमानो वृषं निवेदमुपगच्छति क्वचित्कालविषमिदराजकुलरक्षसाप हृदप्रियमदसासु प्रमृतिक इव विगतजीवलक्षण आस्ते कदाचिन्मनोरोधोपगतपितृपितामहास्त्य सत्सदि स्वप्ननिर्वृतलक्षणामनुभवति क्वचित् गृहाश्रमकर्मचोदनादिभिरगिरिमारुरुक्षमाणो लोकव्यसनकर्षितमना कण्डकशर्कराक्षेत्रं प्रविशन्निवसीदन्ति क्वचित् दुःखसहेन कायाभ्यन्तरपत्निना गृहीतसार स्वकुटुम्बाय क्रुध्यति स एव पुनर्निद्रा जगगृहीतोऽन्ते तमसि मग्नशून्यारण्य इव शेते नान्यल्किञ्चदवेद शव इवादविद्धः कदाचित् भग्नमानदंष्ट्रो दुर्जननन्दनशूलैरब्धनिद्राक्षणो व्यदितहृदयेनानुक्षीयमाण विज्ञानोन्दकूपेन्दवल् पतति कर्हिस्मच्चल्क्याममधुलवान् विजिन्वन् यदा परदार परद्रव्याणवरुन्दानो राज्ञा स्वामिभिर्वो निगतः पतत्यपारे निरये अदच्चत्तस्मादुभयदाभिः कर्मास्मिन्नात्मन संसारवानप्पनमुदाहरन्ति मुक्तस्तदो यदि बन्धादेव दत्त उभाचित्तरति तस्मादपि विष्णुमित्र इत्यनवस्थितिः क्वचित् शीतवात्याद्यनेकादिदैविकभौतिकात्मीयानां दशानां प्रतिनिवारणे कल्पो दुरन्तचिन्तया विषण्ण आस्ते क्वचिन्मिदो व्यवहरन् यत्किञ्चिदमन्येभ्यो वा कागानिका मात्रमप्यहरन् यत्किञ्चिद्वा विद्वेषमेधि वित्तशाठ्यात् अध्वन्युमिष्मिन्न उपसर्गास्तदा सुखदुःखरागद्वेषभयादिवान प्रमादानोन्मशोकमोहलोभमात्सर्यशेषवमान क्षुप्तितपिता साधिव्याधिजन्मजरारणमनादयः क्वापि देवमायया स्त्रिया भुजलतोपगूढप्रसक्कन्न विवेकविज्ञानो यद्विहारगृहारम्भाकुलहृदयस्तदाश्रयवा सक्तसुधकुदुहितकळत्रद्वाषादिभागलोकविचेष्टितापकृतहृदय आत्मानमजिदात्मनभारन्ते तमसि प्रहिणोति कजातिधीश्वरस्य भागवतो विष्णोर्चक्रात् परमाणादिद्विपरादापवरोलोपलक्षणात् परिवर्तनेन वयसा रंहसा हरद आब्रह्मतृणस्तम्भादीनां भूतानाम निमिषदो मिषदां वित्रसहृदयस्मेश्वेश्वरां कालचक्रे निजायुधं साक्षात् भगवन्तं यज्ञपुरुषमादृत्य पाकण्ठदेवता कङ्गगृद्राभकवडया प्रायो आर्यसमय परिकृता साङ्गेत्यानाभिदत्ते यदा वाकण्डिभिरात्मव्यञ्जितैस्त तत्रुवञ्जितो ब्रह्मकुलं समावगस्तेषां शीलमुपनयादि श्रौतसामार्थकर्मणानुष्ठानेन भगवतो यज्ञपुरुषस्याराधनमेव तदोचरचयन् शूद्रकुलं भजते निगमाचारे शुद्धिदो यस्य मिथुनीभाव कुडुम्बरणं यदा वानरजाते तत्रापि निरवरोध स्वैरेण विहरन्नृपबुद्धिरन्योन्य मुखनिरीक्षणादिना ग्राम्यकर्मणैव विस्मृतकलावधिः क्वचिद्रुमपदे वैदार्कितेषु गृहेषु रंस्यं यदा वानरसुतदारवत्सलो व्यवायक्षणः एवमध्वन्यवरुन्दानो मृत्युजगभयादः समसि गृही कन्दनप्राये क्वचिचिदवादाद्यनेका दैविकभौतिकात्मीयानां दुःखानां प्रतिनिवारणे कल्पो दुरन्तविषयविषण्ण आस्ते
क्वचिन्मिदो व्यवहरन् यत्किञ्चिदनुपमयादि वित्तशाठेन क्व दीक्षीणयदशन्या शयन्यासनानुद्यपोगो विहीनो यावद प्रतिलब्धमनोरथोपगदाने अवसिदः समधि तदतो अवमानादीनि जनादभिलभते एवं वित्तव्यधिशङ्गविवृद्धवैरानुबन्धो अभिपूर्वभासवनया मिद उद्वहत्यब्धाभावहति एतस्मिन् संसारध्वनि नानाक्लेशोपसर्गबाधित आवन्न विबन्नो यत्र यस्मधु हवावेतरस्तत्र विसृज्य जातमुपादाय शोचमुह्यन् बिभ्यद्विवदन् क्रन्दन् संहृष्णन् गायन्नस्यमान साधुवर्जितो नैवावर्तेद्याभि यद आरब्ध एष नरलोकसार्थो यमध्वनः पारमुपगच्छान्दनि यदिदं योगानुशासनं न वा एतस्य वरुन्धते यस्यन्न दण्डा मुनय उपशमशीला उभरदात्मना समवगच्छन्ति यदभिदिगि भजनीयदो यज्विनो ये वै राजर्षयः किन्तु परं मृदे शयिनीरन्नस्यामेव मामे यदि कृतवैरानुबन्धायां विसृज्य स्वयमुपसंहृताकां कर्मवल्लीमवलम्ब्य तदपापदः कथञ्चिन्नरगर्धाद्विमुक्तः पुनरप्येवं संसाराध्वनि वर्तमानो नरलोकसार्थमुपयाति एवमुपरि गतो अपि तस्येदमुपगायन्ति आशभस्वेकराजर्षेन्मनस्साभिमहात्मनः नानुवर्त्माहति नृपो मशीकेव गुरुत्मदः योधुत्स्यासन्दारसुदान् सुहृद्राजन् हृदस्पृशः जगव्युवैव मलवधुत्तमश्लोककलालसः योधुत्स्यर्जान् क्षितिसुदस्वजानार्दस्दारान् पार्थ्यान् श्रियं सुरवरै सदयावलोकान् नैचन्यनृपस्जुदितं महतां मरुद्विड् सेवानुरक्तमनसामववो विफल्गुणः यज्ञाय धर्मपदये विधिनैपुणाय योगाय साङ्ख्यक्षिरसे प्रकृतीश्वराय नारायणाय हरये नम इद्युदारम् आस्यन्मृगत्वम् अभिय समुदाजहार य इदं भागवत सभाजिदावदाद गुणकर्मणो राजर्षेर्वरतस्यानुचरितं स्वस्त्ययनामश्यं धन्यं यशस्यं स्वर्ग्यापवर्ग्यं वानुशृणोत्याख्यास्यत्यभिनन्दति च सर्वा एवाशिष आत्मन आशास्तेन काञ्चन परद इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे वरदोपाख्याने पारोक्षविवरणं नाम चतुर्थोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द